अथ द्वादशोऽध्यायः देवीचरितमाहात्म्यं श्रीदेव्युवाच हेभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहिता तस्याहं सकलां बाधां नाशयिष्याम्यसंशयं मधुकैडभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वल् वथं शुम्भनिशुम्भयो अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसा श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चिल् दुष्कृतोत्था न चापदा न भविष्यति दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वा न राजता न शस्त्रानलतो यौघाल् कदाचिल् सम्भविष्यति तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महल् उपसर्गानशेषांस्तु महामारिसमुद्भवान् तथा त्रिविधमुल्पादं माहात्म्यं शमयेन्मम ह्यत्रैतल्पठ्यते सम्यं नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थिरं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैदच्चरितम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृताम् प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैदन्माहात्म्यं श्रुत्वा भक्तिसमन्विता सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्विता मनुष्योमल्प्रसादेन भविष्यति न संशया श्रुत्वा ममैतन्माहात्म्यं तथा चोल्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्ददे च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च निर्भर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेवनाशनं सर्वं ममैदन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबरिहणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिं हरण्ये प्रान्तरे वापि दावाग्निपरिवारिता दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वावनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आकूर्णितो वा तेन स्थितः पोते महार्णवे पतल्सु चापि शस्त्रेषु
संग्रामे भृशदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन्ममैतच्चरितं नरो मुच्येत संगडाल् मम प्रभावाल् सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता। तेऽपि देवा निरातङ्गाः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारया। दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे। निशुम्भे च महावीर्ये शेषाः पातालमाययु। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूयः कुरुते भूप जगतः परिपालनं। तयैदन्मोह्यते विश्वं सैव विश्वं प्रसूयते। सा याचिता च विज्ञानं तुष्टारुद्धिं प्रयच्छति। व्याप्तं तयैदल् सकलं ब्रह्माण्डं मनुजेश्वर। महाकाल्या महाकाले महामारी स्वरूपया सैवकाले महामारी सैवसृष्टिर्भवत्यजा। स्थितिं करोति भूतानां सैवकाले सनातनी। भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे। सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते। स्तुता सम्पूजिता पुष्पैर्धूपगन्धातिभिस्तथा ददाति वित्तं पुत्रांश्च मतिम्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देवीचरितमाहात्म्यं नाम द्वादशोऽध्यायः। ॐ श्रीमहादेव्यै नमः।